निजदेवीं मातरं श्रियं वासयमयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जाते तन्नो लक्ष्मीं प्रचोदयात्। पुष्यति विश्वमानुषको सास्यामदा समाध्यन्वया आयुजा सहस्कृतेन सहसा सहस्वगा मन्युरिन्द्रो मन्युरेवास देवो। घनरूपाय नमः ओं घनाभरणधारिणे नमः ओं घनाचारविलेपाय नमः ओं खज्योताय नमः ओं मन्दाय नमः ओं मन्दज्येष्ठाय नमः ओं महनीयगुणात्मने नमः ओं मत्यपावनपदाय नमः ओं महेशाय नमः ओं छायापुत्राय नमः ओं शर्वाय नमः ओं शरणीतोपधारिणे नमः ओं चरस्थिरस्वभावाय नमः ओं चञ्चलाय नमः ओं नीलवर्णाय नमः ओं नित्याय नमः ओं नीलान्तरनिभाय नमः ओं नीलाम्बरविभूषाय नमः ओं निश्चलाय नमः ओं वेद्याय नमः ओं विधिरूपाय नमः ओं विरोधाधारभूमये नमः ओं भेदास्पदस्वभावाय नमः ओं वज्रदेहाय नमः ओं वैराग्यराय नमः ओं वीराय नमः ओं वीतरोगभयाय नमः ओं विपत्परम्परेशाय नमः ओं विष्णुवन्द्याय नमः ओं रुद्रवाहाय नमः ओं गूढाय नमः ओं कूर्मायङ्गाय नमः ओं गुरूपिणे नमः पत्नी समेताय नमः ओं श्रेष्ठाय नमः ओं मितभाषे नमः ओं कष्टोघनाशिकाय नमः ओं पुष्टिदाय नमः स्तुत्याय नमः स्तोत्रगम्याय नमः।